इतः परं सवर्णम् इति एका संज्ञा अस्ति। सवर्णसंज्ञा अत्यन्तं प्रधाना काचित् संज्ञा, यथा इत्संज्ञा इत्यादि विषये उक्तम् एवं सवर्णम् इति काचित् संज्ञा वर्तते। सवर्णसंज्ञायाः विषये अवगन्तव्यं चेत् तत्र अन्ये केचन विषयाः ज्ञातव्याः भवन्ति। वर्णाः अर्थात् संस्कृते कति वर्णाः सन्ति, तेषां भेदाः के वर्तन्ते इति एकः विषयः। द्वितीयम् उच्चारणम् इति विषयः। वर्णानाम् उच्चारणस्थानं किम्, स्थानं किं, प्रयत्नः कः। अत्र अंशद्वयमस्ति, तद्विषये पुनः विवरणम् अग्रे करिष्यामि। स्थानं प्रयत्नः इति विषयद्वयम्। एवञ्च वर्णाः के वर्तन्ते संस्कृते, तेषाम् उच्चारणं कथम् इति अंशद्वयं सवर्णसंज्ञायाः अवगमनार्थम् अपेक्षितम्। किं सवर्णम् इति वक्तुम् इदम् अंशद्वयम् अपेक्षितम्। वर्णाः, वर्णानाम् उच्चारणम्, उच्चारणस्थानम्, उच्चारणप्रयत्नः। अतः इतः परं सिद्धान्तकौमुद्याम् अयमेव विषयः निरूपितः अस्ति। आदौ वर्णाः कति वर्तन्ते इति उच्यते, ततः परं वर्णानाम् उच्चारणस्थानं किम्, उच्चारणप्रयत्नः कः इति विषये विवरणं दीयते। इत्ययम् इतः परं कौमुद्यां प्रधानः विषयः। तद्विषये एव महती चर्चा कौमुद्यां वर्तते, वर्णाः, तेषाम् उच्चारणस्थानम्। अतः तद्विषये प्रथम आदौ वर्णानां विषये पश्यामः, वर्णाः कति वर्तन्ते इति। ततः परं कौमुदीं पुनः पठामः। ततः उच्चारणविषये किमस्ति इति जानीमः, ततः पुनः कौमुदीं पठामः। इत्येवं क्रमः। यदि गतपाठ इदानीं यः विषयः उक्तः, इत्संज्ञा, प्रत्याहारः इत्यादि यः विषयः उक्तः, तद्विषये यदि इतोपि प्रश्नाः अवशिष्टाः सन्ति, इदानीं गूगल ग्रुप् निर्मितमस्ति, तत्र प्रश्नान् योजयन्तु। ये जानन्ति ते उत्तरं वदन्तु, तेन च सर्वेषां प्रयोजनं भवति। यतः सर्वे प्रश्नाः, सर्वेषाम् उत्तराणि पाठकाले न शक्यन्ते। पाठस्य समयमितिः अस्ति इति कारणात् सर्वे विषयाः अत्रैव चर्चयितुं न शक्यन्ते। अतः तत्र योजयन्तु। बहवः प्रायः अत्र उत्तरं ज्ञातवन्तः स्युः, ते उत्तरं वदन्तु, तेन सर्वेषां विषयावगमनं भवति। अतः सर्वेषां प्रश्नानाम् उत्तरम् अत्र न दीयते इति चिन्ता न करणीया। इदानीं वर्णाः, कति वर्णाः वर्तन्ते इति चेत् त्रिविधाः वर्णाः संस्कृते सन्ति। स्वराः, व्यञ्जनानि, अयोगवाहाः इति तृतीयम्। संहत्य 59 59 वर्णाः संस्कृते वर्तन्ते। के स्वराः इति चेत् स्वराणां त्रिधा विभागः, ह्रस्वः, दीर्घः, प्लुतः इति। किन्तु सर्वेषां ह्रस्वः, दीर्घः, प्लुतः इति भेदः नास्ति। केषाञ्चन वर्णानां त्रयः अपि भेदाः वर्तन्ते, ह्रस्वः, दीर्घः, प्लुतः इति। तत्र आरम्भतः पश्यामश्चेत् अकारः अस्ति। अकारस्य ह्रस्वः अकारः वर्तते, दीर्घः अकारः वर्तते, एवं प्लुतः अकारः वर्तते। आ इति ह्रस्वः, दीर्घः, प्लुतः। एते प्रसिद्धाः, अन्यासु भाषासु अपि वर्तन्ते। एवम् इकारस्य ह्रस्वः, दीर्घः, प्लुतः, उकारस्य ह्रस्वः, दीर्घः, प्लुतः, ऋकारस्य ह्रस्वः, दीर्घः, प्लुतः। एवं चतुर्णां सर्वेपि भेदाः
वर्तन्ते। ततः लकारः लकारः संस्कृते एव अस्ति इत्युक्तं प्रायः अन्यासु भाषासु नास्ति, प्रसिद्धभाषासु नास्ति। लकारस्य दीर्घः नास्ति, ह्रस्वः लकारः वर्तते, प्लुतलकारः प्लुतः लकारः वर्तते, दीर्घः लकारः नास्ति। नास्ति इत्यस्य तस्य प्रयोगः कुत्रापि नास्ति इत्यर्थः। उच्चारणं न शक्यते इत्यर्थः न, उच्चारणं शक्यते एव, किन्तु तस्य प्रयोगः संस्कृतभाषायां नास्ति इत्यर्थः। अतः ह्रस्वलकारस्य प्रयोगः अस्ति, प्लुतलकारस्य प्रयोगः अस्ति, दीर्घलकारस्य प्रयोगः संस्कृते नास्ति। ततः एकारः एकारः ह्रस्वः एकारः संस्कृते न प्रयुज्यते। अन्यासु भाषास्तु अस्ति, उदाहरणार्थं कन्नड भाषायां ह्रस्वः एकारः वर्तते, किन्तु संस्कृते ह्रस्वः एकारः नास्ति। अतः उच्चारणकाले वेङ्कटेशः इति संस्कृतज्ञः कथम् उच्चारयति? वेङ्कटेशः, वेङ्कटेशः इति न उच्चारयति। वेङ्कटेशः इत्युक्ते ह्रस्वः एकारः उक्तः भवति। वेङ्कटेशः इति चेत् अयं दीर्घः एकारः। अतः संस्कृते दीर्घः एकारः एव, ह्रस्वः नास्ति। एवम् ऐकारस्य विषये ओकारस्य औकारस्य च विषये एतेषां ह्रस्वभेदाः न वर्तन्ते। अतः 5 ह्रस्वभेदाः, ह्रस्वाः 8 दीर्घाः 9 प्लुताः संहत्य 22 स्वराः संस्कृते। अत्र 4 इति लिखितम्, अत्र 3 इति लिखितं। तस्य कारणम् अस्ति, पुनः कदाचित् तद्विषये विवरणं करोमि। सर्वत्र 3 इत्येव अस्ति, केवलम् ऐ औ इत्यत्र 4 इति लिखितमस्ति। तत्र भ्रान्त्या न लिखितं, सकारणं लिखितमस्ति। इदानीम् इदम् अत्र किमपि चित्रमस्ति। किमर्थम् इदं लिखितम् इति चेत् ह्रस्वः दीर्घः प्लुतः, अत्र कश्चन कालः अस्ति। ह्रस्व उच्चारणकालः वर्तते, दीर्घोच्चारणकालः कश्चन वर्तते, एवं प्लुतोच्चारणकालः वर्तते। कियान् कालः ह्रस्वोच्चारणकालः, कियान् दीर्घोच्चारणकालः, कियान् इति प्रश्नः भवितुमर्हति। तदर्थं व्याकरणशास्त्रे कुक्कुटऋत अनुकरणम् इति वदन्ति। कुक्कुटस्य ऋते तत्र एतादृशकालस्य अवगमनं भवति। कु कु इति सः ह्रस्वकालं, ह्रस्वसदृशकालम् उच्चारयति, दीर्घसदृशकालम् उच्चारयति, प्लुतसदृशकालम् उच्चारयति। अतः तत्सादृश्येन वयं ह्रस्वदीर्घप्लुतोच्चारणकालस्य विषये ज्ञातुं शक्नुमः इति इदम् उदाहरणत्वेन व्याकरणग्रन्थे दीयते। अस्तु, एवञ्च स्वराः 22 स्वराः वर्तन्ते। एते स्वराः पुनः त्रिविधाः: उदात्ताः, अनुदात्ताः, स्वरिताः इति। तत्र पुस्तकेषु उदात्तः, अनुदात्तः, स्वरितः कथं लिख्यते इति पश्यामश्चेत् सामान्यतः तस्य अवगमनं भवति। तत्र उदात्तो नाम चिह्नं किमपि न भवति। अत्र पश्यन्ति चेत् उपरि अपि चिह्नं न भवति, अधः अपि चिह्नं न भवति। तथा यद्यस्ति तर्हि सः उदात्तः इति सामान्यतः वक्तुं शक्यते। एवमेव अधः रेखा वर्तते चेत् अनुदात्तः, उपरि रेखा अस्ति चेत् स्वरितः इति पुस्तकेषु, तत्र वेदपुस्तकेषु यदा चिह्नानि भवन्ति तस्य अयम् अर्थः।
सूत्रस्य उदात्तसंज्ञाविधायकं सूत्रमपि वर्तते, तत्तु वयं कौमुद्यां पश्यामः, तस्य कः अर्थः इति तत्रैव चिन्तयामः। किन्तु यदा उदात्तः अनुदात्तः इति वेदपठनकाले व्यवहारः क्रियते तदा एतम् अंशं मनसि निधाय व्यवह्रियते। तत्र लेखनसम्बद्धतया यदि रेखा नास्ति तर्हि उदात्तः, अधः रेखा चेत् अनुदात्तः, उपरि रेखा अस्ति चेत् स्वरितः इति। उदाहरणार्थं शन्नो मित्रः इति अस्ति चेत् शन्नो इति स्वरितः, मि अयम् अनुदात्तः, एवं रु रु इति अयं स्वरितः इत्येवं वक्तुं शक्यते। एते भेदाः स्वराणामेव, व्यञ्जनानां न भवति। व्यञ्जनस्य उदात्तः व्यञ्जनस्य कश्चन भेदः न भवति। उपरि रेखाद्वयमपि कदाचित् भवति, पुस्तके रेखाद्वयम्, एवं रेखाद्वयम् अपि कदाचित् स्थापयन्ति, तस्य दीर्घस्वरितः इति नाम। स्वरितः एव किन्तु दीर्घस्वरितः इति व्यवहारः क्रियते। अस्तु, एवञ्च व्यञ्जनानाम् अयं भेदः न, स्वराणामेव भेदः, उदात्तः अनुदात्तः स्वरितः इति। अत्र नो इति अस्ति चेदपि ओकारस्य स्वरितः अयं, न तु नकारस्य। अतः व्यञ्जनानाम् उदात्तादिभेदाः न भवन्ति इति प्रधानम्। Is the pronunciation depend on the type of swaras? Satyam. The pronunciation swaram avalambe eva bhavati. Yatha shanno mitrasham varunaha shanno bhavatvaryama. एवं तत्र स्वर लेखनं यथा अस्ति तद्वत् उच्चारणम् अपि अथवा उच्चारणम् अवलम्ब्य लिख्यते, लेखनम् अवलम्ब्य उच्चार्यते। यतः वेदः श्रुतिः खलु, प्रथमं तु उच्चारणं प्राप्तं, ततः परं लेखनम् आरब्धम्। इदानीं लिखितं दृष्ट्वा उच्चारणं क्रियते। एवञ्च किमुक्तं मया एतावता, स्वराः वर्तन्ते। स्वराः कति स्वराः? 22 स्वराः। ते त्रिधा विभक्ताः, उदात्तः अनुदात्तः स्वरितः इति। पुनः द्विधा विभागः वर्तते, अनुनासिकः अननुनासिकः इति। तद्विषये चर्चा कृता, लण् इत्यत्र अनुनासिकः इत्यपि उक्तम्। अनुनासिकः नाम नासिकायाः साहाय्येन उच्चारणं क्रियते चेत् अनुनासिकः। नासिकाम् अनुसृत्य, नासिकाम् अवलम्ब्य उच्चारणं चेत् अनुनासिकः। नासिकायाः साहाय्यं विना उच्चारणं चेत् अननुनासिकः इति व्यवस्था। लेखने तु तत्र अर्धचन्द्राकृतिः एतादृशं चिह्नम् उपयुज्यते अनुनासिकः इति दर्शयितुम्। एवञ्च किम् उक्तं भवति? स्वराः वर्तन्ते, ते त्रिधा विभक्ताः, ह्रस्वः दीर्घः प्लुतः इति। सर्वेषां वर्णानां सर्वे भेदाः न सन्ति। केषाञ्चन ह्रस्वः अपि अस्ति, दीर्घः अपि अस्ति, प्लुतः अपि अस्ति। केषाञ्चन उदाहरण लकारस्य दीर्घः नास्ति, ए ओ ऐ औ एतेषां ह्रस्वः नास्ति। ततः किं ह्रस्वः दीर्घः प्लुतः प्रत्येकम् अपि त्रिधा विभक्तः, उदात्तः अनुदात्तः स्वरितः। ह्रस्व उदात्तः अर्थात् ह्रस्वः उदात्तः, ह्रस्वः अनुदात्तः, ह्रस्वः स्वरितः। एवं दीर्घः उदात्तः, दीर्घः अनुदात्तः, दीर्घः स्वरितः। प्लुतः उदात्तः, प्लुतः अनुदात्तः, प्लुतः स्वरितः। पुनः द्विधा विभागः, उदात्ते अनुनासिकः अननुनासिकः, अनुदात्ते अनुनासिकः अननुनासिकः। एवं तत्र विभागाः वर्तन्ते। अतः इदानीम् अकारं स्वीकुर्मः चेत्
अकारं यदि स्वीकुर्मः तर्हि अकारस्य कति भेदाः भवन्ति? 18 भेदाः भवन्ति। ह्रस्वः अकारः, दीर्घः, प्लुतः, ह्रस्वे पुनः उदात्तः, अनुदात्तः, स्वरितः, उदात्तः ह्रस्वः अकारः, तत्र पुनः अनुनासिको वा अननुनासिको वा, अतः अनुनासिकः उदात्तः ह्रस्वः अकारः, अनुनासिकः अननुनासिकः उदात्तः ह्रस्वः अकारः। एवं अकारस्य 18 भेदाः भवितुमर्हन्ति। अस्तु, यदि अ इति लिखामि अथवा एवं द्विधा लिखामः, एवं लिखामि चेत् प्रथमः अकारः कीदृशः? ह्रस्वः उदात्तः अननुनासिकः। द्वितीयः कीदृशः? ह्रस्वः उदात्तः अननुनासिकः। एवं दीर्घस्य अपि भेदाः। अस्तु, संहत्य 18 भेदाः अकारस्य भवन्ति। एवं इकारस्य, उकारस्य, ऋकारस्य च 18 भेदाः। लकारस्य 12 एव। किमर्थं 12 एव? लकारस्य दीर्घः नास्ति, दीर्घः लकारः नास्ति, अतः 6 भेदाः न्यूनाः भवन्ति। एते सर्वेपि न्यूनाः भवन्ति, तस्मात् 12 भेदाः। ए ऐ ओ औ एतेषामपि 12 एव। किमर्थं 12? एतेषां ह्रस्वः नास्ति, ह्रस्वभेदाः न वर्तन्ते, दीर्घः वर्तते, प्लुतः वर्तते, अतः 12। अस्तु, इत्येवं स्वराः, स्वराणां विभागाः। ततः व्यञ्जनानि। व्यञ्जनानि हल् इति पदेन प्रयुज्यन्ते। माहेश्वरसूत्रे प्रत्याहारः चेत् हल् इति। तत्र कवर्गः, चवर्गः इत्येवं विभागः अस्ति, अन्यासु भाषासु अपि वर्तते। वर्गस्य अन्तः न अन्तर्भवन्ति के 4 वर्णाः, य, र, ल, व, श, ष, स, ह। एते वर्गस्य अन्तः न अन्तर्भवन्ति। संहत्य 33 व्यञ्जनानि वर्तन्ते। तत्र कश्चन विशेषः इति चेत् य, व, ल एतेषां विषये 3 वर्णाः, य, व, ल, एतेषाम् अनुनासिकभेदः अपि अस्ति, अननुनासिकभेदः अपि अस्ति। अनुनासिकयकारः वर्तते, अननुनासिकयकारः वर्तते। य, य, व, व, ल, ल इत्येवम् अनुनासिकः, अननुनासिकः इति विभागः अस्ति। यवलानामेव, अन्येषां व्यञ्जनानां नास्ति। ककारः अनुनासिकः इति नास्ति, अथवा चकारः अनुनासिकः इति नास्ति। यवलाः अनुनासिकाः वर्तन्ते। अस्तु, अत्र यवल मया अकारः योजितः अस्ति। किमर्थम् इति चेत् उट्टङ्कनं तथा न शक्यते, यद्यपि एवं लेखनीयम्, एवमेव लेखनीयं भवति अनुनासिकयकारः इति दर्शयितुं, किन्तु तथा उट्टङ्कनं न शक्यते इत्यतः य इति अकारं योजयित्वा मया लिखितमस्ति। अन्यथा एतावदेव, अनुनासिकः वकारः, अनुनासिकः लकारः, एतावदेव लेखनीयम्। अस्तु, एवं लिखामि चेत् यदि कुत्रापि पुस्तके एवं भवति तदा कः अर्थः? ककारात् परं यः अकारः अस्ति सः अनुनासिकः इत्यर्थः। क प्लस् अ, अयम् अकारः अनुनासिकः इत्यर्थः, ककारः अनुनासिकः न। किन्तु यवलानां विषये तु यवलाः एव अनुनासिकाः, ते एव अनुनासिकाः भवितुमर्हन्ति इति भेदः।
कश्चन प्रश्नः अस्ति, लकारः नास्ति वा संस्कृते इति। समीचीनः प्रश्नः। लकारः सामान्यतः नास्ति, कदाचित् वेदे प्रयुज्यते। अग्निमीळे पुरोहितम् इति ऋग्वेदे प्रथममन्त्रः, तत्र लकारः अस्ति। किन्तु सः लकारः कदा भवति इति सूत्राणि वर्तन्ते। वस्तुतः तत् अग्निम् ईडे, डकारः अग्निमीडे इति। डकारः ल इति उच्चार्यते। तत्र नियमाः सन्ति, कदा डकारः ल इति वक्तव्यः इति विषये नियमः अस्ति। अतः तत्र ल इति उच्चारणं। वस्तुतः सः डकारः एव। अतः ल इति कश्चन अन्यः वर्णः संस्कृते नास्ति। अस्तु। इत्येवं व्यञ्जनानां विषये ङ ञ ण नाम एते सर्वदा अनुनासिकाः। एतेषाम् अननुनासिकभेदः नास्ति, सर्वदा अपि अनुनासिकाः। ततः अयोगवाहाः। अयोगवाहाः चत्वारः: अनुस्वारः, विसर्गः, जिह्वामूलीयः, उपध्मानीयः। एते अयोगवाहाः इति कथ्यन्ते। किमर्थम् अयोगवाहाः इति पदम् इति चेत् अत्र कश्चन विषयः अस्ति। अयोग, योगः नाम तत्र योजनम् इत्यर्थः। अयोग, योजनं नास्ति। कुत्र योजनं नास्ति इति चेत् अस्माभिः माहेश्वरसूत्राणि पठितानि। माहेश्वरसूत्रेषु कुत्रापि अनुस्वारः, विसर्गः, जिह्वामूलीयः, उपध्मानीयः वा नासीत्। अतः माहेश्वरसूत्रे एतेषां योगः पठनं नास्ति। अतः अयोगाः। किन्तु वाहाः अर्थात् प्रयोगः एतैः विना न सम्भवति। संस्कृते पदप्रयोगः, वाक्यप्रयोगो वा एतैः विना, एतैः वर्णैः विना न भवति। अतः अयोगवाहाः माहेश्वरसूत्रेषु न पठिताः, किन्तु प्रयोगं वहन्ति, निर्वहन्ति। अतः वाहाः, तस्मात् अयोगवाहाः इति नामकरणं कृतम्। अतः अनुस्वारः, विसर्गः, जिह्वामूलीयः, उपध्मानीयः चत्वारः अयोगवाहाः। अनुस्वारः नाम कः इति भवन्तः जानन्त्येव। तत्र लेखने एवं बिन्दुं लिखन्ति। अनुस्वारः इति कश्चन अन्यः वर्णः। अत्र एकः विषयः प्रधानः, नाम अ एवम् अनुनासिकं लिखामः, अ इति अनुस्वारम् अपि लिखामः। अत्र कश्चन विशेषः अस्ति। अ इति यदा लिखामि, प्रथमं यदस्ति अनुनासिकः अकारः यः वर्तते, अयम् अकारस्य एव कश्चन भेदः। अनुनासिकः अकारः एव अयम्। यथा दीर्घः यथा निरनुनासिकः अकारः वर्तते, एवम् अनुनासिकः अकारः वर्तते। एतावनेव। किन्तु द्वितीयं यदुदाहरणमस्ति, अकारः पुनः अनुस्वारः, अत्र वर्णद्वयमस्ति। अकारः एकः वर्तते, अनुस्वारः अपि वर्तते। अयम् अन्यः वर्णः, अकारस्य भेदः न। अनुस्वारः इत्येव अन्यः वर्णः, अकारः एव अन्यः वर्णः। अतः लेखने बहु साम्यमिव भाति, किन्तु कश्चन विशेषः अत्र अस्ति। प्रथमम् उदाहरणम् अनुनासिक अकारस्य, तत्र एकः एव वर्णः अस्ति। द्वितीयम् उदाहरणम् अकारः पुनः अनुस्वारः, द्वयमपि वर्तते। तत्र अकारः अन्यः, अनुस्वारः अन्यः, वर्णद्वयम् अस्ति इति स्मर्तव्यम्। ततः विसर्गः। विसर्गः तु प्रसिद्धः, बिन्दुद्वयं लिखन्ति। जिह्वामूलीयः। जिह्वामूलीयः नाम तत्र ककारः अथवा खकारः, अनयोः प्राक् यदुच्चारणं भवति। उदाहरणार्थं काकः कृष्णः, काकः कृष्णः इति चेत् विसर्गः। काकः कृष्णः, काकः कृष्णः, पिकः कृष्णः,
अत्र उच्चारणभेदं प्रायः भवन्तः अवगच्छन्ति। तस्य जिह्वामूलीयः इति नाम। अयं यः वर्णः अस्ति काकः कृष्णः इत्यत्र अयं विसर्गः न, अयं जिह्वामूलीयः इति कथ्यते। तत्र अर्ध एतादृशचिह्नं कदाचित् पुस्तकेषु दृश्यते। ततः उपध्मानीयः, उपध्मानीयः पकारः अथवा फकारः यद्यस्ति तर्हि उपध्मानीयस्य उच्चारणं श्रूयते। बालकः पठति, बालकः पठति इत्युक्ते विसर्गः अस्ति, विसर्गस्य उच्चारणं बालकः पठति इत्यदि उच्यते, तर्हि अत्र उपध्मानीयः वर्तते। एवम् उपध्मानीयस्य लेखनं बहुधा एवमपि कुर्वन्ति, एवं कुर्वन्ति, एवं भिन्नप्रकाराः सन्ति लेखने, किन्तु अर्धविसर्गसदृशचिह्नं दृश्यते लेखने। अस्तु, एवञ्च एते अयोगवाहाः चत्वारः। अतः एतावता किमुक्तं, त्रिविधाः वर्णाः सन्ति, 22 स्वराः, तेषां पुनः भेदः उदात्तः अनुदात्तः स्वरितः, तत्र प्रत्येकम् अपि अनुनासिकः अननुनासिकः इत्येवं द्विधा विभक्तः वर्तते। व्यञ्जनानि 33 वर्तन्ते, तत्र यवलाः द्विधा विभक्ताः, अनुनासिकः अननुनासिकः इति। अयोगवाहाः 4, माहेश्वरसूत्रेषु न दृश्यन्ते किन्तु प्रयोगं निर्वहन्ति, अतः ते अयोगवाहाः। संहत्य 59 वर्णाः संस्कृतभाषायां प्रसिद्धाः। अस्तु, इत्येतावान् विषयः निरूपितः। इतः परं किं कुर्मः, एतद्विषये कौमुद्यां किम् अस्ति इति पश्यामः। इदानीम् अग्रिमभागः, सिद्धान्तकौमुद्याम् अग्रिमभागः एतस्मिन् विषये एव वर्तते, वर्णानां विभागः इत्ययमेव विषयः। इदानीं केऽपि प्रश्नाः एतद्विषये अवशिष्टाः सन्ति चेत् प्रष्टुं शक्नुवन्ति। 10 निमेषाः अवशिष्टाः, अन्यथा कौमुदीं पठामः। महोदय इदानीं योगः नाम सम्बन्धः वा? सत्यं, योगः इत्यस्य सम्बन्धः इति वक्तुं शक्यते। एवञ्च माहेश्वरसूत्रेषु न पठिताः इत्येव, सम्बन्धः नास्ति, न सम्बन्धः नास्ति इत्यस्य तत्र न पठितम् इत्यर्थः। महोदय, अनुस्वार मकारो मध्ये उच्चारणे भेदः अस्ति वा? कथं श्रूयते? अनुस्वारस्य उच्चारणं कथम् इति प्रश्न, अनुस्वार मकारयोः उच्चारणे भेदः अस्ति वा इति पृष्टं, सम्यक्, किन्तु उच्चारणविषये इतः परम् उच्यते। मया उक्तम् अंशद्वयमस्ति इति, वर्णाः कति वर्तन्ते इति एकः विषयः, वर्णानाम् उच्चारणं कथम् इति द्वितीयः विषयः। कः क्रमः मया आद्रियते? प्रथमं वर्णाः कति सन्ति इति एतावता निरूपितं, तद्विषये सिद्धान्तकौमुद्यां किम् अस्ति इति पठामः। ततः परं वर्णानाम् उच्चारणविषये कः विषयः इति मया निरूप्यते, ततः परं पुनः सिद्धान्तकौमुदीं पठामः। अतः अयं विषयः इतः परम् आगमिष्यत्येव। केन सूत्रेण अयोगवाहानां ग्रहणं माहेश्वरसूत्रेषु न सन्ति इति प्रश्नः क्रियते। केन सूत्रेण अयोगवाहानां ग्रहणम् इत्यस्य कः अर्थः? माहेश्वरसूत्राणि प्रत्याहारनिर्माणार्थं कृतानि। संस्कृते कति वर्णाः सन्ति इति निरूपणं माहेश्वरसूत्राणां लक्ष्यं न। प्रत्याहारनिर्माणार्थं माहेश्वरसूत्राणि लिखितानि। वर्णास्तु लोकतः एव सिद्धाः, तदर्थं सूत्रं तु नापेक्षितं। यानि पाणिनिना सूत्राणि लिखितानि तानि सूत्राणि निर्मातुं माहेश्वरसूत्राणि अपेक्षितानि, अर्थात् प्रत्याहारद्वारा तस्य माहेश्वरसूत्राणाम् उपयोगः। अतः माहेश्वरसूत्रे नास्ति इति कारणात् अन्येन केनापि सूत्रेण उक्तमस्ति वा इति चिन्तनीयं नास्ति। वर्णास्तु लोकतः एव ज्ञायन्ते। अम् अह किम् इति प्रश्नः अस्ति। प्रश्नस्य विवक्षा का इति न ज्ञायते। अयोगवाह
इत्यस्य अर्थः कः इति पुनः पृष्टम्. Ayoga means they are not mentioned in Maheshwara Sutras. Therefore, Ayoga. But without those letters, we can't pronounce Sanskrit words. Ataha Vaha. So Yoga nasti. Maheshwara Sutreshu Patanam nasti. Ataha Ayogaha. किन्तु प्रयोगस्य निर्वहणार्थम् अपेक्षिताः अतः वाहाः इति. उपध्मानीय जिह्वामूलीय अनयोः उच्चारणे भेदः वर्तते. उदाहरणं काकः कृष्णः बालकः पठति. उच्चारणविषये इतोपि अहम् अग्रे वदाम्येव. इदानीं वर्णाः कति सन्ति इत्येव उक्तम्. विस्तारणमिति अन्यः विषयः. तद्विषये पुनः विवरणं भवत्येव. उच्चारणस्थानं किम्, उपध्मानीयस्य उच्चारणस्थानं किम् इति यदा ज्ञायते तदा अनयोः भेदः स्पष्टः भवति. कदा उपध्मानीयस्य प्रयोगः इति सामान्यतः इदानीम् उक्तम्. पकारः अथवा फकारः इति वर्तते, अल्पप्राणः महाप्राणः यदा वर्तते तदा उपध्मानी विसर्गात् परं यदि पकारः अथवा फकारः अस्ति उपध्मानीयस्य उच्चारणं क्रियते. तद्विषये सूत्रं किम् इति यदि प्रश्नः तत्तु सन्धिप्रकरणस्य अध्ययनकाले ज्ञायते. Similar to the justification given for the ra pratyahara, even hal etc. will have an extra letter if we don't use ha in its place, isn't it? Why such an extra letter is used in all such pratyaharas ending with l? एवं नाम सर्वत्रापि एतादृशः एव प्रत्याहारः कर्तुं शक्यते इति. किन्तु सर्वत्रापि अकारेण प्रत्याहारः क्रियते चेत् कथं ज्ञायते इति पुनः प्रश्नः. इदानीं ह इति उक्तं चेत् कियत्पर्यन्तं हकारादारभ्य कियत्पर्यन्तं स्वीकरणीयं. हल् इति न उक्तं, ह इति उक्तं. हकारात् परं यकारः अस्ति. ह य द्वयोः ग्रहणं वा, ह य वार चतुर्णां ग्रहणं वा, अथवा हयवरट् लण् हल् पर्यन्तं ये वर्णाः सन्ति सर्वेषां ग्रहणं वा इति कथं ज्ञायते. यदि सर्वत्र अकारः एव क्रियते चेत् समस्या अधिका भवति इति भाति. समस्यायाः अल्पत्वं किमपि न सिद्ध्यति. अल्पाक्षरत्वम् आनेतव्यम्. अल्पाक्षरत्वम् आनेतव्यम् इति कारणेन असन्दिग्धम् इति पदमस्ति. सन्देहः अपि न्यूनः भवेत्. बहवः सन्देहाः न उत्पादनीयाः. यदि बहवः सन्देहाः उत्पाद्यन्ते तर्हि सन्देहनिवारणार्थमेव महान् प्रयासः. अतः अल्पाक्षरत्वं गच्छति. तदा बहूनि अक्षराणि अपेक्षितानि सन्देहनिवारणार्थं. विवरणमेव करणीयं भवति पाणिनिना किमर्थम् एवम् उक्तम् इति. अतः अल्पाक्षरत्वं न सिद्ध्यति तदा. Is Jihvamuliya ka kha only or can pa pha also is Jihvamuliya? Same question for Upadhmaniya. एवं ka kha अनयोः विषये एव जिह्वामूलीयः इति. नाम यदा ककारः अथवा खकारः एतौ परे भवतः तदा एव जिह्वामूलीय उच्चारणं भवति. यदा फकारः अथवा पकारः परे भवति तदा उपध्मानीयः. तत्र मिश्रणं नास्ति. क ख उपध्मानी जिह्वामूलीयः, प फ अनयोः विषये उपध्मानीयः. न इत्यत्रापि अकारः एव अनुनासिकः वा. न इत्यत्र कुत्र न इति अस्ति. न इत्यत्रापि अकारः एव अनुनासिकः वा. न नाम कुत्र इति न ज्ञातं. लण् इत्यत्र अकारः इत्युक्तम्. अयं न इत्यत्र नाम कः. उच्चैरुदात्तः नित्यैरुदात्तः नित्यैरुदात्तः सूत्रं वर्तते खलु. सूत्रस्य अध्ययनं कुर्मः एव. सूत्रस्य कः अर्थः इति वयं पठामः. तदर्थम् इतः परं कौमुदी द्रष्टव्या एव. अतः तद्विषये चिन्ता मास्तु. येषां प्रश्नानाम् उत्तरम् अग्रे लभ्यते तेषां प्रश्नानाम् उत्तरं पूर्वम् अहं न वदाम्येव. अतः तद्विषये पुनः वयं पठामः. उत्तरम् अग्रे लभ्यते. अतः पुनः पुनः तदेव न उच्यते. अग्रे यदा पठामः तदा तस्य उत्तरं प्राप्नुमः. सूत्र सर्वेषां सूत्राणां विवरणं कौमुद्याम् अस्त्येव. अतः यत्किमपि सूत्रं भवतु तस्य विवरणम्
प्राप्नुमः। पाठितविषये प्रश्नः अस्ति तदा उत्तरं वदामि। अतः तद्विषये अन्येषां येषाम् उत्तरम् अग्रे प्राप्यते तेषाम् उत्तरम् इदानीं न वदामि। अम् अह इति स्वरौ किम्? अम् इत्यत्र अनुस्वारः स्वरः न, अयोगवाहः इति उक्तं खलु। अकारः स्वरः, अनुस्वारः अन्यः वर्णः, अयं स्वरः न। अह इत्यत्रापि अकारः स्वरः, विसर्गः अन्यः वर्णः, सः स्वरः न। अतः अम् अह इति स्वरौ किम् इति चेत् स्वरः अपि अस्ति, अयोगवाहः अपि अस्ति तत्र। ककारे परे, हियर परे मीन्स बिफोर और आफ्टर, आफ्टर इत्यर्थः। ककारे परे नाम ककार शुड बी आफ्टर समथिंग, सम लेटर। सूत्रेषु विसर्गस्य विसर्जनीयः इति व्यवहारः कुतः? विसर्जनीयः इति व्यवहारः अस्ति, विसर्जनीयः इति समानार्थकं पदं, विसर्गः इत्यस्य विसर्जनीयः इति समानार्थकं पदं। वैराग्य व्यञ्जनेषु न, वर्गीय व्यञ्जनेषु न। वर्गीय व्यञ्जनेषु न इत्यत्र अकारस्य संज्ञा इति कथनेन किमपि प्रयोजनं नास्ति। नाम माहेश्वरसूत्रेषु कस्य संज्ञा इति चिन्तनेन प्रत्याहारस्य निर्माणं भवति। क ख ग ख ङ च छ ज च ञ इत्यत्र यः अकारः उच्यते सः उच्चारणार्थः तादेव, तस्य तत्र कस्यापि संज्ञा न भवति। कु कु खु गु खु ङु इति वक्तुं न शक्यते, अतः अकारं योजयित्वा क ख ग ख ङ इति वदामः। अतः तत्र वर्गीयव्यञ्जनेषु कस्य संज्ञा इति नास्ति। माहेश्वरसूत्रेषु कस्य संज्ञा न इति चिन्तनीयं। किमर्थं? प्रत्याहारनिर्माणार्थं तदपेक्षितम्। My question was, are ka, kha and ka both are jihvamuliya? Same question with upadhvaniya. एवं द्वयमपि जिह्वामूलीयमेव। ककारे खकारे च परे जिह्वामूलीयः भवति। एवं पकारे फकारे च परे उपध्मानीयः भवति। उभयोः परयोः अपि समानं। ककारः वा भवतु खकारः वा भवतु सः जिह्वामूलीयः इत्येव, तत्र भेदः नास्ति। अस्तु, यत् स्लैड् मया कृतमस्ति, स्लैड् अहं गूगल् ग्रुप् मध्ये एव स्थापयामि, एवञ्च सर्वे तत्रैव प्राप्तुं शक्नुवन्ति। अतः यत् अद्यतनपाठस्य स्लैड् अपि अहं ग्रुप् मध्ये एव स्थापयामि। यस्य अपेक्षा अस्ति ते ततः एव स्वीकर्तुं शक्नुवन्ति। अतः इतोपि प्रश्नाः अवशिष्टाः सन्ति चेदपि भवन्तः गूगल् ग्रुप् मध्ये स्थापयन्तु। ये जानन्ति ते उत्तरं वदन्तु, एवञ्च तत्र चर्चा भवति, सर्वेषां प्रयोजनाय शक्यते। अतः सर्वेषां प्रश्नानां, तदेव मया पुनः पुनः उच्यते, सर्वेषां प्रश्नानाम् उत्तरं पाठकाले दातुं न शक्यते। पाठस्य सीमितः अवधिः अस्ति। अतः प्रश्नाः बहवः भवितुम् अर्हन्त्येव, प्रश्नाः न प्रष्टव्याः इति न, किन्तु सर्वेषां प्रश्नानाम् उत्तरम् अत्र दातुं न शक्यते। अतः एव ग्रुप् निर्मितमस्ति। तत्र प्रश्नान् पृच्छन्तु, उत्तराण्यपि लिखितुं ये जानन्ति ते लिखितुं शक्नुवन्ति, अन्यथा अहं कदाचित् लिखामि। एवञ्च तत्र अधिका चर्चा भवितुमर्हति। साक्षात् पाठस्य अवगमनं कुत्रापि न जातं चेत् अत्र प्रष्टुं शक्नुवन्ति। पुनः ये विषयाः अग्रे आगमिष्यन्ति तेषां विषये विवरणम् अग्रे करिष्याम्येव। अतः तादृशप्रश्नान् पूर्वमेव पृच्छन्ति चेत् प्रयोजनं नास्ति। तद्विषये विवरणम् अग्रे भविष्यत्येव। सूत्रसम्बद्धं किमपि अस्ति तत्तु सूत्रस्य विवरणकाले ज्ञायते। उच्चारणसम्बद्धम् अस्ति, मया उक्तम् उच्चारणविषये अग्रे उच्यते इति, तदा पृच्छन्ति चेत् प्रयोजनाय भवति। पूर्वं पृच्छन्ति चेत् अहम् उत्तरं दातुं न शक्नोमि। अतः किञ्चित् व्यवस्थितरूपेण यदि प्रश्नं पृच्छन्ति तर्हि पाठः शीघ्रतया अग्रे गच्छति। अस्तु, अतः अद्य अत्र समापयामः। अग्रिमपाठे कौमुदीं पुनः पठामः। एतत् सम्बद्धतया कौमुद्यां किम् अस्ति इति पठामः। अस्तु, तर्हि मङ्गलं करिष्यामि। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्त कौमुदीयं विरच्यते।